स्फुटं स्फटिक सप्रभं स्फुटितहाटक श्रीजटं शशांकदलशेखरं कपिलफुल्लनेत्रत्रयं तरक्षुवरकृत्तिमद्भुजगभूषणं भूतिमत् कदानुशिति कंठते वपुरवेक्षते वीक्षणं त्रिलोचन विलोचने लसति ते ललामायिते स्मरो नियमघस्मरो नियमिनाम भूद्भस्मसात् स्वभक्तिलतया वशी कृतवती सतीयं सती स्वभक्तवशगो भवानपि वशी प्रसीद प्रभो महेश महितोऽसि तत्पुरुष पूरुषाग्र्यो भवान् अघोररिपुघोरते नवमवामदेवाञ्जलिः नमः सपदि जातते त्वमिति पञ्चरूपोऽञ्चितः प्रपञ्चय च पञ्चवृन् मम मनस्तमस्ताडय रसाघनरसानलानिलवियद्विवस्वद्विधु प्रयष्टृषु निविष्टमित्यज भजामि मूर्त्यष्टकम् प्रशान्तमुत भीषणं भुवनमोहनं चेत्यहो वपुंषि गुणपुंषिते हमहमात्मनोऽहम्भिदे विमुक्तिपरमाध्वनां तव षडध्वनामास्पदं पदं निगमवेदिनो जगति वामदेवादयः कथञ्चिदुपशिक्षिता भगवतैव संविद्रते वयं तु विरलान्तराः कथमुमेष तन्मन्महे कठोरितकुठारया ललितशूलया बाहया रणड्डमरया स्फुरद्धरिणया सखट्वाङ्गया चलाभिरचलाभिरप्यगणिताभिरुन्नृत्यतः चतुर्दश जगन्ति ते जय जयेत्ययुर्विस्मयम् पुरुत्रिपुररन्धनं विविधदैत्यविध्वंसनं पराक्रमपरम्परा अपि परा न ते विस्मयः अमर्षबलहर्षितक्षुभितवृत्तनेत्रत्रयो ज्वलज्वलनहेलया शलभितं हि लोकत्रयम् सहस्रनयनो गुहः सहसहस्ररश्मिर्विदुः बृहस्पतिरुतात्पतिः ससुरसिद्धविद्याधराः भवत्पदपरायणा श्रियमिमामगुः प्रार्थिनां भवान् सुरतरुर्दृशं दिशशिवां शिवावल्लभा तव प्रियतमादतिप्रियतमं सदैवान्तरम् पयस्युपहितं घृतं स्वयमिव श्रियो वल्लभम् विभिद्य लघुबुद्धयः स्वपरपक्षलक्षायितम् पठन्ति हि लुठन्ति ते षठहृदःशुचाशुण्ठिताः विलासनिलयश्चिता तव शिरस्ततिर्मालिका कपालमपि ते करे त्वमशिवोऽस्यनन्तर्धियां तथापि भवतः पदं शिव शिवेत्यदो जल्पताम् अकिञ्चन न किञ्चन व्रजिनमस्त्यभस्मीभवत् त्वमेव किल कामधुक् सकलकाममापूरयन् अपि त्रिनयनः सदा वहसि चात्रिनेत्रोद्भवम् विषं विषधरान् दधत्पिबसि तेन चानन्दवान् विरुद्धचरितोचिता जगदधीशते भिक्षुता नमः शिव शिवा शिवा शिव शिवार्धकृन्ता शिवम् नमो हर हरा हरा हर हरान्तरीं मे दृशम्।
नमो भव भवा भव प्रभव भूतये संपदाम् नमो मृढ नमो नमो नम उमेश तुभ्यं नमः सतां श्रवण पद्धतिं सरतु सन्नतोक्तेत्यसौ शिवस्य करुणांकुरात् प्रतिकृतात् सदा सोदिता इति प्रथित मानसो व्यधित नाम नारायणः शिवस्तुतिमिमां शिवां लिकुच सूरिसूनुः सुधीः इति श्रीनारायणपण्डिताचार्यविरचिता शिवस्तुतिः।